तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दः प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् वज्रनखाय विद्महे तीक्ष्णदग्गुस्त्राय धीमहि तन्नो नारसिंहः प्रचोदयात् भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् वैश्वानराय विद्महे लीलाय धीमहि तन्नो अग्निः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् सहस्रपरमा देवी शतमूला शताङ्कुरा सर्वगो हरतमे पापं दूर्वादस्वप्ननाशिनी काण्डात् काण्डात् प्ररोहन्ति परुषः परि एवानो दूर्वे प्रतनु सहस्रेण शतेन च या शतेन प्रतनोष सहस्रेण विरोहति तस्यास्ते देवीष्टके विधेम हविषा वयं तस्य क्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धरा शिरसाधारयिष्यामि रक्षस्ववां पदे पदे भूमिर्धेनुर्धरणी लोकधारिणी जातवेदसे